ரைட்டில் அவள் மாமா ரைட்டில் அங்கிட்டு நின்னுங்க. இங்க வந்துருங்க. சார், பாபு அண்ணா வரையான்னு கேட்குறாங்க. नमस्ते अस्तु वायुरायाण ददाय कृष्णवे उपाभ्यां सदे नमो बाहुभ्यां तदङ्गणे परिजे तन्मनोहे विश्वदः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः स्वाहा। ॐ हिरण्यभागवे हिरण्यवर्णाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः स्वाहा। मीनाक्षि अम्बिकाय नमो नमः स्वाहा। उक्कनाथस्वामिने नमो नमः स्वाहा। परिवारदेवताभ्यो नमो नमः स्वाहा। ग्रामदेवताभ्यो नमो नमः स्वाहा। एल्लै देवताभ्यो नमो नमः स्वाहा। ॐ ग्रामदेवता एल्लै देवता परिवार देवताभ्यो सहिताय साङ्काय साहिताय स पत्नी पुत्र परिवार समेताय मीनाक्षी अम्बिका समेत सुखनाथ स्वामिने नमो नमः स्वाहा।